विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय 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 विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्।
विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय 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 विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः
सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ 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 सूर्यपुत्राय
विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः प्रचोदयात्। ॐ सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः शौरिः
सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः सूर्यः प्रचोदयात्। ॐ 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 सूर्यपुत्राय विद्महे मृत्युरूपाय धीमहि तन्नः सूर्यः प्रचोदयात्।